देव श्रीगर्भ परमेश्वरः कारणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थानस्थानदो ध्रुवः परद्दिक् परमस्पष्टः तुष्टः पुष्टः सुरेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवप्रदुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरलोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रसंवत्सरो दक्षो विश्रामो विश्वदक्षिणः स्थावरस्थावरं प्रमाणं बीजमव्ययम् अर्धो नर्धो महाकोशो महाभोगो महानः आयुर्विघ्नस्तविष्टो भूतधर्मयूपो महामतः नक्षत्रणे विनक्षत्री क्षमः क्षामः समीनः यज्ञयज्ञो महेशस्य क्रतुसत्रं सदागतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुहृदः सुमुखः सूक्ष्मः सुघोषः सुखदः सुखः मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वामशो व्यापी नैकात्मा नैककर्मकृत् वत्सलो वत्सलो वत्सीलग्नगर्भोदनेश्वरः धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशो विधाता कृतलक्षणः गवस्तिनेमि सत्त्वस्वा सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवगुरुः उत्तरोगोपतिर्गोप्ता ज्ञानगम्यपुरातनः शरीरभूतभूतभोक्ता कपीन्द्रो गुरुदक्षिणः सोमपोमुतपः सोमा पुररिपुरुषोत्तमः विनयोदय सत्यसन्धो दासा दासात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो मितविक्रमः अम्बो निधिरनन्तात्मा महोदतिशयोऽन्तः आदो महानस्वाभाव्यो द्विधामित्रप्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्माङ्गविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदक्षरमहासुन्दरकृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो कवीरो गहनो गुच्चकचक्रधारः वेदास्वाङ्कोचितः कृष्णो दृढः सङ्कर्षणोच्युतः वर्णो वारणो वृक्षा पुष्कराक्षो महामनः भगवान् परमानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सविष्णुर्गतिसत्तमः सुरन्वाकण्डपरशुद्राविणो द्रविणप्रदः दिवस्वः सर्वदुर्व्यासो वाचस्पतिरयोनितः त्रिसामा सामगः सामा निर्वाणं भेषजं विशत् सन्न्यासवृक्षमशान्तो निष्ठा शान्तिपरायणः शुभाङ्गशान्तितः स्रष्टा कुमुदः कुवलेशयः गोवितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षः श्रीवासः श्रीपतिः श्रीमताम्बरः श्रीधर श्रीश श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमालोकत्रयाश्रयः स्पर्शस्कन्धस्तरानन्दो नैर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा संकीर्तिच्छिन्नसंशयः उदीर्णः सर्वदक्षुर्मनीषः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकशोकनाशनः आश्लिष्टानक्षुणो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरः प्रद्युम्नो मितविक्रमः कालनेमिना वीरः शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशवा हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देशवपुर्विष्णु वीरोऽनन्तो जनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मणि ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोदरः महागतिर्महायज्ञो महायज्ञो
पूर्णप्रियः पूर्णपूरयिता पुण्यकीर्तिरनामयः मनोजवतीर्थरदो वसुदेता वसुप्रदः वसुप्रदो वासुदेवो वसुवसुमनाभिः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासासु ब्राह्मणः भूतावासो वासुदेवः सर्वासु निलयोर्नलः तत्परा तत्परो दुर्तो दुर्धरोदापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिशताननः एको नैकसहस्रपदमुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनान्तरी वीरः विषमशून्यो वृताशीलजलस्थलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदुर् सुमेधा मेधदो धन्यः सत्यमेधाधराधरः तेजो वृषो धृतिधरः सर्वशस्त्रभृताम्बरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुर्चतुर्व्यूहः चतुर्गतिः चतुरात्मा चतुर्भावः चतुर्वेदविदेकपाः समावर्तो निवृत्तात्मा दुर्गयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः स्तुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दररत्ननाभः सुलोचनः अर्को वाचस्पति जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्य सर्वभागीश्वरेश्वरः महाव्रतो महाकर्तो महाभूतो महानिधिः कुमुदः कुन्दलः कुन्दः पर्जन्यः पावनो नलः अमृतांशो वृषभो सर्वज्ञः सर्वतो मुखः सुरवरः सुरसिद्धः शानुनान्द्रविशोदनः सहस्राक्षी सप्तजिह्वा सप्तैदा सप्तवाहनः अमूर्तिरणगोचिन्यो भयनाशनः अणुबृहत्कुशस्थूलो गुणभूमिगुणो महान् अद्भुतस्वतुरस्वांशो वंशवर्धनः भारभृत्पतियो योगी योगीशः सर्वकामदः आश्रमश्रवणक्षामः सुपन्नो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमैतादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रिया भोगः प्रियकृत्प्रीतिवर्धनः विहाय योगी सूर्यदिक्सुरविभुः रविर्विलोचनः सूर्यः सविता रविलोचनः अनन्तो भोक्ता सुखदो नैकदो व्रजः अनिर्विण्णः सरामः श्रीलोकाधिष्ठानमद्भुतः सनातनतमः कपिलव्ययः स्वस्ति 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 दक्षिणः अरौद्रः कुण्डली चक्री विक्रम योगितशासनः शब्दान्तिकः शब्दसमः शिशिरः शर्वरीकरः अक्रूरपेशलो दक्षो दक्षिणशमिनाम्बरः दिग्गतमो वीतभयः पुण्यश्रवणकीर्तनः उदारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरारक्षणसन्तो जीवनः पर्यवस्थितः अनन्तरूपोऽनन्तश्रीजितमन्युर्व्यापः चतुरश्रो कबीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भो जन्मो जन्मादिर्भीमो भीमपराक्रमः आधारणे योगाचा पुष्पः सा प्रजातरः ऊर्ध्वयस्य प्रजाचारः प्राणदः प्रणवः प्रमाणं प्राणनिलयः प्राणदुर्प्राणजीवनः तत्त्वं तत्त्वविवेकात्मा जन्म मृत्युजरादिः पूर्ववस्वः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञकृत्
చక్రీ చనందకి శ్రీమన్నారాయణో విష్ణు వాసుదేవో విరక్షతు వనమాలి ఈశాంగి శంకి చక్రీ చనందకి శ్రీమన్నారాయణో విష్ణు వాసుదేవో విరక్షతు ఇది బ్రహ్మే యస్యామి సవస్య మహాత్మనః నామ్నాం సహస్రవిద్యానాం అశేషేణ ప్రకీర్తితం జైరం శృణుయాన్ నిత్యం యచ్చరామి మనోరమే సహస్రనామప్రియం రామనామవరాననే శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామవరాననే శ్రీరామ రామ రామేతి రమే రామే మనోరమే సహస్రనామ తత్తుల్యం రామనామవరాననే శ్రీరామ నామవరాననే ఓం నమః. మా అందరూ అష్టాక్షరి మంత్రాన్ని లోపల జపం చేసుకోండి. ఇక్కడ ఒక్క మనిషి ఉన్నట్లు ఎక్కడా వినపడకూడదు. అసలు ఏమన్నా మాట్లాడాలనుకుంటే అర్జెంట్ అంటే బయటకు వెళ్ళిపోయి మాట్లాడాలి. లోపల వాటికి ఎవ్వరు నోరు ఇప్పడానికి వీలు. అంటే మీరెందుకు మాట్లాడుతున్నారంటే నేను ఒక్కదాన్ని మాట్లాడితే మీరు అందరూ తెలుసుకోండి. అందుకని నేను మాట్లాడతాను. ఎవ్వరు అష్టాక్షరి మంత్రం జపం చేసుకుంటూ కూర్చోండి. వాళ్ళు ఏం చేస్తున్నారో దాన్ని చూస్తూ ఉండండి. వాడు ఏమైనా మనం చేయమంటే చదవమంటే చదవండి, వద్దంటే మాట్లాడతాం. మేమెవరూ రాము, వాళ్ళెవరు లేదు అవైలబుల్గా. అందుకని మీకు మీరే అని స్టార్ట్ చేయండి. కర్త కర్మ క్రియే ప్రవీణ్ స్వామి